प्रियमित्राणि नमस्कारः। संस्कृत संवर्धन प्रतिष्ठानेन प्रस्तूयमाने प्रथमकक्षायाः अनुशिक्षणे भवतां हार्दं स्वागतम्। अद्य वयं प्रथमपाठस्य एतं भागं पठामः। आरम्भं कुर्मः। आदौ वयं किञ्चित् परिचयं प्राप्नुमः। अधुना शीतकालः अस्ति। एतत् चित्रं पश्यामः। अस्मिन् चित्रे जनाः उष्णवस्त्रं धृतवन्तः सन्ति। केचन तु अग्निं परितः उपविष्टवन्तः सन्ति। एतत् चित्रं शीतकालं बोधयति। ग्रीष्मकालः। अधुना एतत् चित्रं पश्यन्तु। अस्मिन् चित्रे सूर्यः प्रचण्डः अस्ति। सूर्यतापकारणात् जनाः स्वेदयुक्ताः सन्ति। अस्मिन् काले जनाः शीतलताम् इच्छन्ति। इदं चित्रं ग्रीष्मकालं बोधयति। वर्षाकालः। एतत् चित्रं पश्यन्तु। अस्मिन् काले जनाः क्षेत्रस्य कर्षणं कुर्वन्ति। वृष्टेः रक्षितुं छत्रस्य उपयोगं कुर्वन्ति। सर्वत्र जलं भवति। बिडालः। एषः बिडालः। एषः कः? एषः बिडालः। पेटिका। अन्तः बहिः। अन्तः बहिः। बिडालः पेटिकायाः अन्तः अस्ति। बिडालः कुत्र अस्ति? बिडालः पेटिकायाः अन्तः अस्ति। बिडालः पेटिकायाः बहिः अस्ति। बिडालः कुत्र अस्ति? बिडालः पेटिकायाः बहिः अस्ति। बालाः चित्रं पश्यामः। उष्ट्रः। एषः उष्ट्रः। आरबः। एषः आरबः। पटकुटी। एषा पटकुटी। बालाः अधुना वयं पाठं पठामः। कश्चित् आरबः, तस्य उष्ट्रः च। शीतकालस्य दिनम् आसीत्। आरबः उष्ट्रस्य उपरि उपविश्य भ्रमणार्थं गच्छन् आसीत्। रात्रौ आरबः पटकुटीं निर्मितवान्, तस्याः अन्तः च प्रविष्टवान्। उष्ट्रः तु बहिः स्थापितः। उष्ट्रः वदति, बहिः बहुशैत्यम् अस्ति, किम् अहं ग्रीवाम् अन्तः करवाणि? अरबः कथयति, अस्तु, भवान् ग्रीवाम् अन्तः करोतु। पुनः उष्ट्रः वदति, बहिः बहुशैत्यम् अस्ति, किम् अहम् अग्रिमौ पादौ अन्तः करवाणि? अरबः वदति, अस्तु, भवान् अग्रिमौ पादौ अन्तः करोतु। उष्ट्रः पुनः वदति, बहिः बहुशैत्यम् अस्ति, किम् अहम् अन्तः प्रविशामि? अरबः वदति, नैव नैव, एषा पटकुटी आवयोः कृते लघ्वी अस्ति। उष्ट्रः वदति, अतः अहम्
अन्तः आगच्छन् अस्मि, भवान् बहिः गच्छति। उष्ट्रः आरबः पाटकुटी अन्तः बहिः एतेषां पदानां प्रयोगं ज्ञातवन्तः छात्राः। अग्रिमे भागे वयं पुनः मेलिष्यामः। धन्यवादः।